श्रीगुरुभ्यो नमः। अयि विद्वद्वरेण्याः प्राचार्याः वीरनारायणपाण्डुरङ्गी महाभागाः सकलजगत्कर्तृप्रसादाल्लब्धधियः वागीश्वरकृपया सुप्राप्तयशस्काः विद्वत्परम्परापरिपूते कर्णाटकप्रान्ते जनिल्लब्ध्वा श्रीविश्वेशतीर्थमहास्वामिचरणानाम् अन्तिके पारम्परिकपद्धत्या अधीतसाङ्गोपाङ्गवेदाङ्गशास्त्राभ्यासवैभवाः सुरभारतीसमर्चकाः वैदिकग्रन्थगम्भीररहस्योद्घाटने चतुराननकल्पाः नव्यन्यायपूर्वमीमांसा प्राचीनभारतीय इतिहास यन्त्रानुवादादि विविधविद्यापारावारपारदृश्वानः कर्णाटकसंस्कृतविश्वविद्यालय वेदान्तसङ्कायाध्यक्षपदविभूषिताः प्रशासकीयकार्यनिपुणाः सम्प्रति पूर्णप्रज्ञसंशोधनमन्दिराख्यायां शोधसंस्थायां निदेशकपदनिर्वाहकाः ऋग्वेदम् आश्रित्य आधुनिकाभिनवक्रान्तिकारी परममहत्त्वपूर्ण विष्णवार्चनभाष्यप्रणयन प्रकटितवैदिकप्रामाण्याः नानाग्रन्थप्रणेतृत्वप्रकटितसारस्वतविभवाः त्रिविधबृहच्छोधप्रकल्प साङ्गोपाङ्गपूर्तिकरणलब्धयशःपुञ्जाः भारतीयदर्शनपरम्परा परमप्रामाणिक अध्यतृत्वेन विद्वत्परिषत्सु मूर्धन्यपदम् अलङ्कुर्वाणाः भारतसर्वकारेण राष्ट्रीयमहर्षिबादरायणव्यासपुरस्कारेण समलङ्कृताः शास्त्रसंरक्षणसंवर्धनादि महोद्देश्यैकबद्धपरिकराः निजज्ञानविज्ञानवृष्ट्या समस्तरसिकविद्वज्जनस्वान्तपरितोषकाः प्रज्ञाप्रगल्भता औदार्य सारल्यगुणविभूषित युवविद्वन्मुकुटमणयः शास्त्ररत्नभूताः प्राचार्याः वीरनारायणपाण्डुरङ्गी महाभागाः कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयेन अस्मिन् मङ्गलमये वर्षे युवसंस्कृतविद्वत्संवर्गे महाकविकालिदाससंस्कृतप्रति राष्ट्रीयपुरस्कारेण सानन्दं सप्रश्रयञ्च सम्माननीक्रियन्ते।